देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसम् सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकम् पावमानी स्वस्त्ययनेः सुदुघा हि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितम् पावमानीर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनेः सुदुघा हि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितम् येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मूर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। अष्टमे भूतसाधने स्वरसं ज्ञानमत्वमे मुना यथेमा ब्रह्मराजन्याः प्राज्ञशो लायचार्याय तस्वाय चारणाय च यो देवानां दक्षिणाय धातुर्नभो
यासमयं मे कामसमृद्धतामुपमादो नमतो बृहस्पते अधियधर्यो अर्हाद्यमद्यभाति क्रतो मज्जनेषु यद्दिदयच्छवसरत प्रजा तदधस्मासु द्रवेण देहि चित्रम् उभयामगृहेतोऽसि बृहस्पतये त्वैषते योनिर्बृहस्पतये त्वा इन्द्रगोमन्निहायाहितिबा सोमग्शतक्रतो विद्याद्भर्ग्रावाभ्यस्तुताम् उपयामगृहे ओसेन्द्राय त्वा गोमातये शते योनिरिन्द्राय त्वा गोमाते ऋतावाहनं वैश्वानरमृतस्य ज्योतिषस्पतिम् अजस्रं घर्ममेमहे उपयामगृहे तोऽसि वैश्वानराय द्वेषते योनिर्वैश्वानराय त्वा वैश्वानरमहरतस्य ज्योतिषस्पतिम् अजस्रं घर्ममेमहे उभयामगृहे तोऽसि वैश्वानराय द्वेषते योनिर्वैश्वानराय त्वा वैश्वानरो न ऊतय अप्रयादुपरावताः अग्निरुग्धेन वाहसाम् उपयामगृहे तोऽसि वैश्वानराय द्वेषते योनिर्वैश्वानराय त्वा वैश्वानरस्य सुमतस्यामराजाहिकम् भुवनानामभिश्रेः यतो जातो विश्वमिदं विचष्ट वैश्वानरो यतते सूर्येण उपयामगृहे तोऽसि वैश्वानराय द्वेषते योनिर्वैश्वानराय त्वा मरुत्वा इन्द्रवृषभोरणाय पिबा सोमा मनुष्वधं मदाय आसिञ्जस्व जठरे मध्वा ऊर्मिन्द्रज्ञराजासि प्रतिपत्सुतानाम् उपयामगृहे ओसेन्द्राय त्वा मरुत्वा दयषते योनिरिन्द्राय त्वा मरुत्वा ते महा इन्द्रो वज्राहस्तषोडशी शर्मा यच्छतो हन्तो पापानयोऽस्मान् वेष्टे उभयामगृहे तोऽसेन्द्राय त्वा षोडशिना यशते योनिरिन्द्राय त्वा षोडशिने अग्निर्षिः पवमानः पाञ्चजन्यः पुरोहितः तमेमहे महागयाम् अनाभिरैरनो पुष्यात्मकोभिरन्वष्टैरनो सर्वेण पुष्टैः अनद्विपदानुचतुष्पदा भयं देवानो यज्ञमृतुत्थानायन्तु आनो गोत्रादर्गृह गोपथे गोसमस्मभ्यग् तनयोऽयन्तु वाजाः विवक्षा अस्य वृषभसत्यसुष्मोष्मभ्यग् सुमागवन् बोधिगोदोः समास्त्वाग्नरतवो वर्धयन्त संवत्सरार्षयो याने सत्या सन्धिव्येन देदेरोचनेन विश्वा आभाहि प्रदिश चतस्रः
सञ्चेभ्यस्वाग्न प्रजाबोधयेनमुच्चतिष्ठमहत् सौभागाय समास्त्वाग्नर्तवो वर्धयन्तो संवत्सरार्षयो याने सत्या सन्दिव्येन देदेहरोचनेन विश्वा आभाहि प्रदिशश्चतस्रः सञ्चेभ्यस्वाग्न प्रजाबोधयेन मुच्चतिष्ठमहत् सौभागाय माचारेषदुपसत्ताते अग्न ब्रह्मा कृष्ण ब्रह्माणस्य यशसः सन्तमान्ये त्वामग्ने वृणते ब्राह्मण इमे शिवो अग्ने संवरणे भवानः सपत्नः नो अभिमादिच्छस्वे गये जागृह्य प्रायुच्छन् इहैवाग्न अधिधारयारयं माध्वा निक्रन्वोर्वचितो निकोरिणः क्षत्रमग्न सुयममस्तुभ्यमुपसत्ता वर्धतान्ते अनिष्टृतः क्षत्रेणाग्न स्वायुस्सज्ञरभस्व मित्रेणाग्न मित्रधेये यतस्वा स जातानां मध्यमस्था येधिराज्ञामग्न विहव्यो दिदिहा अधिनिहो अधिश्रद्धोत्यचित्तिमत्यरो अधिमग्न विश्वाह्यग्न दुरिता सह स्वाधास्मभ्यग्न सह वेरज्ञरयिन्दाः अनाधृष्यो जातवेद अनष्ट्रतो विराळग्न क्षत्रभृद्देदिहीहा विश्वा आशाः प्रमुञ्चन्मानुषेर्भियः शिवाभिरद्य परे पाहि नो वृधे बृहस्पते सवितर्बोधयेनज्ञ सज्ञशेतञ्चित्सन्तराज्ञ सज्ञशेषाधि वर्धयेनं महते सौभागाय विश्वायन मनो मदन्तो देवाः अमोत्र भूयादथ यद्यमस्य बृहस्पते अभिषत्तेरमुञ्जः प्रत्योहतामश्विनाः मृत्युमस्माद्देवानामग्ने भिषजाशचेभिः उद्भयन्तमसस्परेष्वः पश्यन्त उत्तरम् देवं देवत्रासौर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वा अस्य समिधो भवन्त्योर्ध्वा शुक्राशोचेग्नश्यग्नः युमत्तमा सुप्रदेकस्य सूर्णोः तनो न पादसोरो विश्ववेदा देवो देवेषु देवः पथो अनक्त्वमध्वा घृतेन मध्वा यज्ञन्नक्षसे प्रीणानो नर शग्सो अग्ने सुकृद्देवः सविता विश्ववारः अच्छायमेति शवसा घृतेन नो वह्निर्नमसा अग्निग्स्रुचो अधरेषु प्रयत्सु
स यक्षदस्य महिमानमग्ने स एं मन्द्रासु प्रयसाः वसुश्चेतिष्ठो वसुधातमश्च द्वारो देवेरन्वस्य विश्वे रताददन्ते अग्नेः उरुप्य च स्वधाम्ना पत्यमानाः ते अस्य योषणे दिव्येन योना उषासा नक्ता इमै यज्ञमावतामधरन्नाः देव्याहोतारा ऊर्ध्वमधरन्नोऽग्नेर्जिह्वामभिगृणीतम् कृणोतन्न स्वेष्टिम् तिस्रो देवेर्बर्हिरेदग् सदन्त्विला सरस्वती भारती महीगृणोना तन्नस्तुरे बमद्बोधम्बुरुक्षोत्पष्टा सुवीरम् रायस्पोषं विष्यदुनाभिमस्मे वनस्पते वसृजारराणस्मना देवेषु अग्नर्हव्यग्नशमिता सोदयाति अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यम् विश्वे देवा हविर्दञ्जोषन्ताम् पिबो अन्नारयवृधस्व मेधा श्वेतस्य शक्ति नियुतामभिश्रेः ते वायवे समानसो वितस्थुर्विश्वे नरस्वपत्यानि चक्रुः रायेण यज्ञतो रोदसी मे राये देवे धिषणा धाति देवम् अधा वायुर्नियुतस्सश्च तस्वा उत श्वेतं वसोधितिर्निरेके वायुरग्रे गायज्ञप्रेसा गङ्गन्मनसा यज्ञम् शिवो नियुद्भ्यः शिवाभिः प्रयाभिर्यासेदाश्वाग्समच्छा नियुद्धर्वाय इष्टये दुरोणे निनोरयज्ञ सुभोज संयुवस्वनिवेरङ्गव्यमश्वञ्जराधाः वायो येते सहस्रिणो रथास्तेभिरागहे नियुत्वान् सोमापेतये एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विघ्नशति च तिस्रभिश्च वहसे त्रिघ्नशता च नियुद्धर्वाय इहता विमुञ्च नियुत्वा अन्वाय अगह्ययज्ञ शुक्रो अयामिते गन्तासि सुन्पतो गृहम् वायो शुक्रो अयामिते मध्वो अग्रं दिवेष्टिषु आयाहि सोमापेतये स्पार्हो देव नियुत्वा ताम् अनो नियुद्भिषतिनेभिरध्वरज्ञ सहस्रिणेभिरुपयाहि यज्ञम् वायो अस्मिन् सवने मादयस्व योऽयं पादस्वस्तिभिः सदा नः तव वायरतस्पते त्वष्टजामातरद्भुता
अभाग्यस्यावृणीमहे हिरण्यगर्भ इत्येषः येन द्यौरुग्रा पृथिवी च दृह्ला येन स्मत्तभित येन नागाः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेमा यं क्रन्दसि अवसादस्तभाने अभ्यैक्षेतां मनसा रजमाने यत्राधिसूर उदितो विभाति कस्मै देवाय हविषा विधेमा आपो हयद्बृहतेर्विश्वमायन् गर्भं दधाना जनयन्तिरग्निं ततो देवानाग्निसमवर्तता सुरेकः कस्मै देवाय हविषा विधेमा यश्चिदापो महिना पर्यपश्यद्दक्षं दधाना जनयन्तिर्यज्ञं यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेमा मानो हिज्ञसे जनिता यः पृथिव्यायो वा दिवज्ञ सत्यधर्मा जजना यश्चापश्चन्द्रा बृहतेर्जन कस्मै देवाय हविषा विधेमा प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो वयज्ञस्याम पतयोरयीनाम् अग्न आयोज्ञेषि पवसा सुवर्जमिषञ्चनः आरे बाधस्वदुच्छुना अग्ने पवस्वस्वपा अस्मै वर्चस्ववीर्यम् दधद्रियं मयि पोषम् अग्निर्षः पवमानः पाञ्चजन्यः पुरोहितः तमेमहे महागयम् अभित्वा शूरनो नुमो दग्धा इव धेनवः ईशानमस्य जगतः स्वर्दृश ईशानमिन्द्रतस्थुषाः नत्वा वा अन्यो दिव्यो न पार्थिवो न जातो न जानिष्यते अश्वायन्तो मघवन्नेन्द्रभाजिनो गव्यन्तस्त्वाहवामहे त्वामेधिहवामहे सातौ भाजस्य कारवाः त्वां वृत्रेष्विन्द्रसत्पादिन्नरस्त्वां काष्ठास्वर्वतः सत्वर्णश्चित्रवज्रहस्तधृष्णुयामहस्तवनो अद्रिवः यामश्वज्ञरध्यमिन्द्रसङ्केरसत्रावाजन्न जिग्युषे कयानश्चित्र आभोवदूति सदा वृधः सखा कयाशचेष्ठया वृता तस्त्वा सत्यो मदानां मज्ञेष्ठो मत्सदन्धसः दृष्ट्वा चेदारुजे वसो
अभेषोढः सखे नाम भिताजरुद्रोडाम् शतं भावस्यूतये यज्ञाव अग्नये गिरा गिरा च दक्षसे प्रप्रावयममृतं जातवेदसं प्रियं मित्रं न शग्नशिषम् ऊर्जोनपातज्ञसहिना यमस्मयुर्दाशे महव्यदातये भवद्वाजेष्वभिता भवद्वृध उत त्राता तनूनाम् संवत्सरोऽसि परिवत्सरोऽसि दावत्सरोऽसेद् वत्सरोऽसि वत्सरोऽसि संवत्सरोऽसि परिवत्सरोऽसि दावत्सरोऽसि वत्सरोऽसि वत्सरोऽसि उषसस्ते कल्पन्तामहोरात्रास्ते कल्पन्ता मर्धमासास्ते कल्पन्तां मासास्ते कल्पन्तामृतवस्ते कल्पन्ताज्ञ संवत्सरस्ते कल्पताम् प्रेत्यायेत्ये सञ्चाञ्च प्रचसारया सुपर्णचिदसितया देवतयाङ्गिरस्मध्रुवस्येद ॐ सर्पानुव एषो अग्नौ कामान् प्रवेशयति यो अग्निनन्वाधाय व्रतमुपैति स यदनिष्ट्वा प्रयायात् अकामप्रीता एनं कामानानुप्रयायुः अतेज अवीर्य स्यात् स जुहुयात् तुभ्यन्त अङ्गिरस्तम विश्वा असुक्षितयः पृथक् अग्ने कामाय येमिद इति कामानेवास्मिन् दधाति कामप्रीता एनं कामा अनुप्रयान्ति तेजस्वी वीर्यावान् भवति सन्ततिर्वा एषा यज्ञस्य यो अग्निनन्वाधाय व्रतमुपैति स यदुद्वायति पिच्छित्तिरेवास्य सा तं प्राञ्छमुद्धृत्य मनसोपतिष्ठेत मनो वै प्रजापतिः प्राजापत्यो यज्ञः मनसैव यज्ञगं सन्तनोति भूरित्याह भूतो वै प्रजापतिः भूतिमेवोपैति इवा एष इन्द्रियेण वीर्येणर्ध्यते यस्याहिताग्नेरग्निरपक्षायति यावच्छम्यया प्रविध्येत् यदि तावदपक्षायेत् तगं संभरेत् इदन्त एकं पर उत एकं तृतीयेन ज्योतिषा संविशस्व संवेशनस्तनुवे चारुरेधि प्रिये देवानां परमे जनित्र इति ब्रह्मणैवैनगं संभरति सैव ततः प्रायश्चित्तिः यदि परस्तरामपक्षायेत् अनुप्रयायावस्येत् सो एव ततः प्रायश्चित्तिः ओषधीर्वा एतस्य पशून्पयः प्रविशति यस्य हविषे वत्सा अपाकृता धयन्ति तान् यद्दुह्यात् यातया अम्ना हविषा यजेत यन्न दुह्यात् यज्ञपरुरन्तर्यात् वायव्या अञ्जवागून्निर्पपेत् वायुर्वै पयसः प्रदापयिता स एवास्मै पयः प्रदापयति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अथोत्तरस्मै हविषे वत्सा नपाकुर्यात् सैव ततः प्रायश्चित्तिः अन्यतरान् वा एष देवान् भागधेयेन व्यर्धयति ये यजमानस्य सायं गृहमागच्छन्ति यस्य सायं दुग्धगं हविरार्तिमार्च्छति इन्द्राय व्रीहीन्निरुप्योपवसेत् पयो वा ओषधयः पय एवारभ्य गृहीत्वोपवसति यत्प्रातः स्यात् तच्छ्रुतं कुर्यात् अथेतर ऐन्द्रः पुरोडाशः स्यात् इन्द्रिये एवास्मै समीची दधाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अथोत्तरस्मै हविषे वत्सा नपाकुर्यात्
सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्थयति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगं हविरार्तिमार्च्छति ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवोभयीः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अथोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्येहन्पत्न्यनालम्भुका भवति तामपरुध्य यजेत सर्पेणैव यज्ञेन यजते तामिष्ट्वोपह्वयेत अमोहमस्मि सा त्वं द्यौरहं पृथिवी त्वं सा माहं ऋक्त्वं तावेहि सम्भवाव सहरेतो दधावहै पुगुंसे पुत्राय वेत्तवै राजस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति अर्ध एवैनामुपह्वयते सैव ततः प्रायश्चित्तिः यद्विषण्णेन जुहुयात् अप्रजा अपशुर्यजमानः स्यात् यदनायतने निनयेत् अनायतनः स्यात् प्राजापत्ययर्चा वल्मीकवपायामवनयेत् प्राजापत्यो वै वल्मीकः यज्ञः प्रजापतिः प्रजापतावेव यज्ञं प्रतिष्ठापयति भूरित्याह भूतो वै प्रजापतिः भूतिमेवोपैति तत्कृत्वा अन्यान् दुग्ध्वा पुनरुहोतव्यं सैव ततः प्रायश्चित्तिः यत्कीटावपन्नेन जुहुयात् अप्रजा अपशुर्यजमानः स्यात् अप्रजा अपशुर्यजमानः स्यात् यदनायतने निनयेत् अनायतनः स्यात् मध्यमेन पर्णेन द्यावा पृथिव्ययर्चान्तः परिधि निनयेत् यावा पृथिव्योरेवैनत्प्रतिष्ठापयति तत्कृत्वा अन्यान् दुग्ध्वा पुनरुहोतव्यं सैव ततः प्रायश्चित्तिः यदपवृष्टेन जुहुयात् अपरूपमस्यात्मञ्जायेत किलासो वा स्यादर्शसो वा यत्प्रत्येयात् यज्ञं विच्छिन्द्यात् स जुहुयात् मित्रो जना अङ्कल्पयति प्रजानन् मित्रोदाधार पृथिवीमुतद्या मित्रः कृष्टीरनिमिषाभिचष्टे सत्याय हव्यं घृतवज्जुहोतेति मित्रेणैवैनः कल्पयति तत्कृत्वा अन्यान् दुग्ध्वा पुनरुहोतव्यं सैव ततः प्रायश्चित्तिः यत्पूर्वस्यामाहुत्यागं हुतायामुत्तराहुतिस्कन्देत् विपाद्भिः पशुभिर्यजमानो व्यर्थ्येत यदुत्तरयाभिजुहुयात् चतुष्पाद्भिः पशुभिर्यजमानो व्यर्थ्येत यत्र वेत्थ वनस्पते देवानां गुह्यानामानि तत्र हव्यानि गामयेति वानस्पत्ययर्चा समिधमाधाय तूष्णीमेव पुनर्जुहुयात् वनस्पतिनैव यज्ञस्यार्ताञ्चानार्ताञ्चाहुति विदाधार तत्कृत्वा अन्यान् दुग्धा पुनरुहोतव्यं सैव ततः प्रायश्चित्तिः यत्पुरा प्रयाजेभ्यः प्राङङ्गारस्कन्देत् अध्वर्यवे च यजमानाय चाकग्गुः स्यात् यद्दक्षिणा ब्रह्मणे च यजमानाय चाकग्गुः स्यात् यत्प्रत्यक् होत्रे च पत्न्यै च यजमानाय चाकग्गुः स्यात् यदुदङ् अग्निधे च पशुभ्यश्च यजमानाय चाकग्गुः स्यात् यदभिजुहुयात् रुद्रो अस्य पशून् घातुकः स्यात् यन्नाभिजुहुयात् अशा अन्तः प्रह्रियेत स्रुवस्य बुध्नेनाभिनिदध्यात् मातमो मा यज्ञस्तमन्मा यजमानस्तमत् नमस्ते अस्त्वायते नमो रुद्रपरायते नमो यत्र निषीदसि अमुं माहिगुंसीरमुं येन स्कन्देत् तं प्रहरेत् सहस्रशृङ्गो वृषभो जातवेदाः स्तोमपृष्ठो घृतवान् सुप्रतीकः मानोहासीन् मेत्थितो नेत्वा जहाम
गोपोषण्णो वीरपोषं च यच्छेति ब्रह्मणैवैनं प्रहरति सैव ततः प्रायश्चित्तिः विवा एष इन्द्रियेण वीर्येणर्ध्यते यस्याहिताग्नेरग्निर्मध्यमानो न जायते यत्राण्यं पश्येत् तत आहृत्य होतव्यम् अग्नावेवास्य अग्निहोत्रगं हुतं भवति यद्यन्यन्न विन्देत् अजायागं होतव्यम् आग्नेयी वा एषा यदजा अग्नावेवास्य अग्निहोत्रगं हुतं भवति अजस्य तु नाश्नीयात् यदजस्या आश्नीयात् यामेवाग्नावाहुतिं जुहुयात् तामद्यात् तस्मादजस्य नाश्यम् यद्यजान्न विन्देत् ब्राह्मणस्य दक्षिणे हस्ते होतव्यम् एष वा अग्निर्वै ईश्वानरः यद्ब्राह्मणः अग्नावेवास्य अग्निहोत्रगं हुतं भवति ब्राह्मणं तु वसत्यै नापरुन्ध्यात् यद्ब्राह्मणं वसत्या अपरुन्ध्यात् यस्मिन्नेवाग्नावाहुतिं जुहुयात् तं भागधेयेन व्यर्धयेत् तस्मात् ब्राह्मणो वसत्यै नापरुध्यः यदि ब्राह्मणं न विन्देत् दर्भस्तम्भे होतव्यम् अग्निवान् वै दर्भस्तम्भः अग्नावेवास्य अग्निहोत्रगं हुतं भवति दर्भागस्तु नाध्यासीत यद्दर्भा नध्यासीत यामेवाग्नावाहुतिं जुहुयात् तामध्यासीत तस्माद्दर्भा नाध्यासितव्या आह यदि दर्भान्न विन्देत् अप्सु होतव्यम् आपो वै सर्वा देवता आह देवता अस्वेवास्य अग्निहोत्रगं हुतं भवति आपस्तु न परिचक्षीत यदापः परिचक्षीत यामेवाप्स्वाहुतिं जुहुयात् तां परिचक्षीत तस्मादापो न परिचक्ष्या आह मेध्या च वा एतस्या मेध्या च तनुवौ सगं सृज्येते यस्याहिताग्नेरन्यैरग्निभिरग्नयः सगं सृज्यन्ते अग्नये बिविचये पुरोडाशमष्टाकपालन्निर्पपेत् मेध्या अंचैवास्या मेध्याञ्च तनुवौ व्यावर्तयति अग्नये व्रतपतये पुरोडाशमष्टाकपालन्निर्पपेत् अग्निमेव व्रतपतिग्स्वेन भागधेयेनोपधावति स एवैनं व्रतमालम्भयति गद्भग्स्रवन्तमगदमकः अग्निरिन्द्रस्त्वष्टा बृहस्पतिः पृथिव्यामवचुश्चोतैतत् नाभिप्राप्नोति निरृतिं पराचैः रेतो वा एतद्वाजिनमाहिताग्नेः यदग्निहोत्रं तद्यच्छ्रवेत् रेतो अस्य वाजिनग्स्रवेत् गद्भग्स्रवन्तमगदमकरित्याह रेत एवास्मिन् वाजिनं दधाति अग्निरित्याह अग्निर्वैरेतोधाः रेत एव तद्दधाति इन्द्र इत्याह इन्द्रियमेवास्मिन् दधाति त्वष्टेत्याह त्वष्टा वै पशूनां मिथुनानागं रूपकृत् रूपमेव पशुषु दधाति बृहस्पतिरित्याह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवास्मै प्रजाः प्रजनयति पृथिव्यामवचुश्चोतैतदित्याह अस्यामेवैनत्प्रतिष्ठापयति नाभिप्राप्नोति निरृतिं पराचैरित्याह रक्षसामपहत्यै याः पुरस्तात् प्रस्रवन्ति उपरिष्टात् सर्वतश्च याः ताभिरश्मिपवित्राभिः श्रद्धां यज्ञमारभे देवा गातुविदः गातुं यज्ञाय विन्दत मनसस्पतिना देवेन वाता अद्यज्ञः प्रयुज्यतां तृतीयस्यै दिवः गायत्र्या सोम आभृतः सोमपीठाय सन्नयितुं पकलमन्तरमाददे आपो देवी शुद्धास्थ इमा पात्राणि शुन्धत उपातङ्क्याय देवानां पर्णवल्कमुतशुन्धत पयो गृहेषु पयो अग्नियासु पयो वत्सेषु पय इन्द्राय हविषे ध्रियस्व गायत्री पर्णवल्केन पयः सोमं करोत्विमम् अग्निं गृह्णामि सुरथं यो मयो भूः य उद्यन्तमारोहति सूर्यमह्ने
आदित्यं ज्योतिषां ज्योतिरुत्तमं श्वो यज्ञाय रमतान् देवताभ्यः वसून् रुद्रानादित्यान् इन्द्रेण सह देवताः ताः पूर्वः परिगृह्णामि स्व आयतने मनीषया इमामूर्जं पञ्चदशी ये प्रविष्टाः तान् देवान् परिगृह्णामि पूर्वः अग्निर्हव्यवाडिहतानावहतु पौर्णमासगं हविरिदमेषां मयि आमावास्यगं हविरिदमेषां मयि अन्तराग्निपशवः देवसगं सदमागमन् तान् पूर्वः परिगृह्णामि स्व आयतने मनीषया इह प्रजा विश्वरूपा रमन्ताम् अग्निं गृहपतिमभिसंवसानाः ताः पूर्वः परिगृह्णामि स्व आयतने मनीषया इह पशवो विश्वरूपा रमन्ताम् अग्निं गृहपतिमभिसंवसानाः तान् पूर्वः परिगृह्णामि स्व आयतने मनीषया अयं पितॄणामग्निः अवाढव्या पितृभ्यः तं पूर्वः परिगृह्णामि अविषन्नः पितुङ्करत् अजस्रन्त्वागं सभापालाः विजयभागगं समिन्धताम् अग्ने दीदाय मे सभ्य विजित्यै शरदः शतम् अन्नमावसथीयम् अभिहराणि शरदः शतम् आवसथे श्रियं मन्त्रम् अहिर्बुद्धियो नियच्छतु इदमहमग्निज्येष्ठेभ्यः वसुभ्यो यज्ञं प्रब्रवीमि इदमहमिन्द्रज्येष्ठेभ्यः रुद्रेभ्यो यज्ञं प्रब्रवीमि इदमहं वरुणज्येष्ठेभ्यः आदित्येभ्यो यज्ञं प्रब्रवीमि पयस्वतीरोषधयः पयस्वद्वीरुधां पयः अपां पयसो यत्पयः ते नमामिन्द्रसगं सृज अग्ने व्रतपते व्रतं चरिष्यामि तच्छके यन्तन्मे राध्यताम् वायो व्रतपत आदित्यव्रतपते व्रतानां व्रतपते व्रतं चरिष्यामि तच्छके यन्तन्मे राध्यताम् इमां प्राचीमुदीचीम् इषमूर्जमभिसग्स्कृताम् बहुपर्णामशुष्काग्राम् हरामि पशुपामहं यत्कृष्णो रूपं कृत्वा प्राविशस्त्वं वनस्पतीन् ततस्त्वामेकविंशतिधा संभरामि सुसंभृता त्रीन् परिधिगस्तिस्रः समिधः यज्ञायुरनुसञ्चरान् उपवेशं मे क्षणं धृष्टिं संभरामि सुसंभृता या जाता ओषधयः देवेभ्यस्त्रियुगं पुरा तासां पर्वराध्यासं परिस्तरमाहरन् अपां मेध्यं यज्ञियं सदेवगं शिवमस्तु मे आच्छेत्तावो मारिषं जीवानि शरदः शतम् अपरिमितानां परिमिताः सन्नह्ये सुकृतायकम् एनो मानिगा अङ्कतमच्छनाहं पुनरुत्थाय बहुला भवन्तु सकृदाच्छिन्नं बर्हिरोर्नामृदो स्योनं पितृभ्यस्त्वाभराम्यहम् अस्मिन् सीदन्तु मे पितरः सौम्याः पितामहाः प्रपितामहाश्चानुगैः सह त्रिवृत्पलाशे दद्भः या अन्प्रादेशसम्मितः यज्ञे पवित्रं पोतृतमं पयो हव्यं करोतु मे इमौ प्राणापानौ यज्ञस्याङ्गानि सर्वशः आप्याययन्तौ सञ्चरतां पवित्रे हव्यशोधने पवित्रे एस्थो वैष्णवी वायुर्वां मनसा पुनातु अयं प्राणश्चापानश्च यजमानमपि गच्छतां यज्ञेश्यभूतां पोतारौ पवित्रे हव्यशोधने त्वया वेदिं विविदुः पृथिवीं त्वया यज्ञो जायते विश्वदानिः अच्छिद्रं यज्ञमन्वेषि विद्वान् त्वया होता सन्तनोत्यर्धमासान् त्रयस्त्रिगंशोऽसि तन्तूनां पवित्रेण सहागहि शिवे यगं रज्जुरभिधानी अग्नियामुपसेवताम् अप्रस्रगं साय यज्ञस्य मुखे उपदधाम्यहं पशुभिः सन्नीतं बिभृताम् इन्द्राय श्रुतं दधि उपवेशोऽसि यज्ञाय त्वां परिवेशमधारयन् इन्द्राय हविः कृण्वन्तः शिवः शग्मो भवासिनः अमृन्मयं देवपात्रम् यज्ञस्यायुषि प्रयुज्यताम् तिरः पवित्रमथिनीताः
आपोधारयमातिगुः देवेन सवित्रोत्पूताः वसोः सूर्यस्य रश्मिभिः गान्धोः पवित्रे रज्जुम् सर्वापात्राणि शुन्धत एता आचरन्ति मधुमद्दुहानाः प्रजापतिर्यशसो विश्वरूपाः बह्वीर्भवन्तीरुपजायमानाः इह व इन्द्रो रमयतु गावः पूषास्थ अयक्ष्मावः प्रजया सकं सृजामि राजस्पोषेण बहुला भवन्तीः ऊर्जं पयः पिन्वमाना घृतं च जीवो जीवन्तीरुपवस्सदेयम् यौश्चेमै यज्ञं पृथिवी च सन्दुहाता धाता सोमेन सह वातेन वायुः यजमाना यन्त्रविनन्दधातु उत्सन्दुहन्ति कलशं चतुर्बिलम् इडा अन्देवीं मधुमतीगं सुवर्विदम् तदिन्द्राग्निजिन्वतगं सूण्डृतावत् तद्यजमानममृतत्वे दधातु कामधुक्षः प्रणो ब्रूहि इन्द्राय हविरिन्द्रियम् अमूयस्य अन्देवानां मनुष्याणां पयोहितं बहुदुग्धीन्द्राय देवेभ्यः हव्यमाप्यायतां पुनः वत्सेभ्यो मनुष्येभ्यः ॐ सं ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्गिस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని
तेभ्यो मनुष्येभ्यः पुनर्दोहाय कल्पतां यज्ञस्य सन्ततिरसि यज्ञस्य त्वा सन्ततिमनुसन्तनोमि अधस्तमसि विष्णवे त्वा यज्ञायापि दधाम्यहम् अद्भिररिक्तेन पात्रेण याः पूताः परिशेरते अयं पयः सोमं कृत्वा स्वाङ्योनिमपि गच्छतु पर्णवल्कः पवित्रं सौम्यः सोमाद्धिनिर्मितः इमौ पर्णं च दर्भं च देवानागं हव्यशोधनौ प्रातर्वेषाय गोपाय विष्णो हव्यगं हि रक्षसि उभावग्नी उपस्तृणते देवता उपवसन्तु मे अहं ग्राम्यानुपवसामि मह्यं गोपतये पशून् देवादेवेषु परा अक्रमध्वं प्रथमाद्वितीयेषु द्वितीयास्तृतीयेषु त्रिरेकादश इहमावत इदगं शकेयं यदिदं करोमि आत्मा करोत्वात्मने इदं करिष्ये भेषजम् इदं मे विश्वभेषजा अश्विना प्रावतं युवम् इदमहगं सेनाय अभीत्वर्यै मुखमपोहामि सूर्यज्योतिर्बिभाहि महत इन्द्रियाय आप्यायतां घृतयोनिः अग्निर्हव्यानुमन्यतां खमङ्क्ष्वत्वचमङ्क्ष्व सुरूपं त्वा वसुविदं पशूनां तेजसा अग्नये जुष्टमभिघारयामि स्योनन्ते सदनं करोमि घृतस्य धारया सुषेवं कल्पयामि तस्मिन् क्षीदामृते प्रतिष्ठा व्रीहीणां मेधसु मनस्य मानः आर्द्रः प्रथस्नुर्भुवनस्य गोपाः श्रुत उत्स्नाति जनितामतीनां यस्त आत्मा पशुषु प्रविष्टः देवानां विष्ठामनुयो वितस्थे आत्मन्वान् सोमघृतवानिः भूत्वा देवान् गच्छ सुवर्पिन्दयजमानाय मह्यम् इलाभूतिः पृथिव्यैरसोमोत्क्रमीत् देवाः पितरः पितरो देवाः योऽहमस्मि ससनियजे यस्या अस्मिनतमन्तरेमि स्वम् इष्टग्स्वं दत्तं स्वं पूर्तग्स्वग्श्रान्तं स्वगं हुतं तस्य मेऽग्निरुपद्रष्टा वायुरुपश्रोता आदित्योऽनुख्याता यौः पिता पृथिवी माता ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని
శృంగారవతులు వేవేలో రాగా బంగారు చేది విటీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవా రంగైన విల్జామరలు వీవా మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కల కల పలుకా
ఓం